ನಮಸ್ಕಾರ. ಭಗವದ್ಗೀತೆಯ 11ನೇ ಅಧ್ಯಾಯ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. श्रीगुरुभ्यो नमः। ಅಥ ಏಕಾದಶೋಧ್ಯಾಯಃ. अथ एकादशोऽध्यायः। ವಿಶ್ವರೂಪದರ್ಶನಯೋಗಃ. विश्वरूपदर्शनयोगः। ಅರ್ಜುನ ಉವಾಚ. अर्जुन उवाच। ಮದನುಗ್ರಹಾಯ ಪರಮಂ मदनुग्रहाय परमं मदनुग्रहाय परमं मदनुग्रहाय परमम् ಗುಹ್ಯಮಧ್ಯಾತ್ಮಸಂಜ್ಞಿತಾಂ गुह्यमध्यात्मसंज्ञितां गुह्यमध्यात्मसंज्ञितां गुह्यमध्यात्मसंज्ञिताम् ಯತ್ವಯೋಕ್ತಂ ವಚಸ್ತೇನ यत्त्वयोक्तं वचस्तेन यत्त्वयोक्तं वचस्तेन यत्त्वयोक्तं वचस्तेन ಮೋಹೋಯಂ ವಿಗತೋ ಮಮ मोहोऽयं विगतो मम मोहोऽयं विगतो मम मोहोऽयं विगतो मम ಮದನುಗ್ರಹಾಯ ಪರಮಂ ಗುಹ್ಯಮಧ್ಯಾತ್ಮಸಂಜ್ಞಿತಾಂ मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितां मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितम् ಯತ್ವಯೋಕ್ತಂ ವಚಸ್ತೇನ ಮೋಹೋಯಂ ವಿಗತೋ ಮಮ यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम ಪೂರ್ಣ ಅನ್ಬಿಡಮ್ಮ ಮೂರ್ ಸಲ ಮತ್ತೆ. मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। ಚೆನ್ನಾಗಂತೆ ಅಮ್ಮ. ಭವಾಪ್ಯಯೌ ಹಿ ಭೂತಾನಾಂ भवाप्ययौ हि भूतानां भवाप्ययौ हि भूतानां भवाप्ययौ हि भूतानां ಶ್ರುತೌ ವಿಸ್ತರಸೋ ಮಯಾ श्रुतौ विस्तरशो मया श्रुतौ विस्तरशो मया श्रुतौ विस्तरशो मया ತ್ವತ್ತ ಕಮಲ ಸಾರಿ ತ್ವತ್ತ ಕಮಲ ಪತ್ರಾಕ್ಷ ಸಾರಿ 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 ಮತ್ತೊಮ್ಮೆ ಹೇಳ್ತೀನಮ್ಮ. ತ್ವತ್ತ ಕಮಲ ಪತ್ರಾಕ್ಷ त्वत्तः कमलपत्राक्ष त्वत्तः कमलपत्राक्ष त्वत्तः कमलपत्राक्ष ಮಾಹಾತ್ಮ್ಯಮಪಿ ಚಾವ್ಯಯಂ माहात्म्यमपि चाव्ययम् माहात्म्यमपि चाव्ययम् माहात्म्यमपि चाव्ययम् ಭವಾಪ್ಯಯೌ ಹಿ ಭೂತಾನಾಂ ಶ್ರುತೌ ವಿಸ್ತರಶೋ ಮಯಾ भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया ತ್ವತ್ತ ಕಮಲ ಪತ್ರಾಕ್ಷ ಮಾಹಾತ್ಮ್ಯಮಪಿ ಚಾವ್ಯಯಂ. त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। ಪೂರ್ಣ ಅಂದ್ಬಿಡು ತಾಯಿ. भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया। त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया। त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया। त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम्। ಚೆನ್ನಾಗಂದಮ್ಮ. ಏವಮೇತದ್ಯಥಾತ್ವ. एवमेतद्यथा तत्त्व। एवमेतद्यथा तत्त्व। एवमेतद्यथा तत्त्व। ಮಾತ್ಮಾನಂ ಪರಮೇಶ್ವರ. मात्मानं परमेश्वर। मात्मानं परमेश्वर। मात्मानं परमेश्वर। ದೃಷ್ಟುವಿಚ್ಛಾಮಿ ತೇ ರೂಪ. द्रष्टुमिच्छामि ते रूप। द्रष्टुमिच्छामि ते रूप। द्रष्टुमिच्छामि ते रूप। ಶ್ವರಂ ಪುರುಷೋತ್ತಮ, ಸಾರಿ, मैश्व ಮೈಶ್ವರಂ ಪುರುಷೋತ್ತಮ. मैश्वरं पुरुषोत्तम। मैश्वरं पुरुषोत्तम। मैश्वरं पुरुषोत्तम। ಏವಮೇತದ್ಯಥಾರ್ಥತ್ವಮಾತ್ಮಾನಂ ಪರಮೇಶ್ವರ. एवमेतद्यथा तत्त्वमात्मानं परमेश्वर। एवमेतद्यतत्त्वानामात्मानं परमेश्वर। एवमेतद्यथा तत्त्वमात्मानं परमेश्वर। द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम. द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम। द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम। द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम। ए ಪೂರ್ಣ ನಮ, ಪೂರ್ಣ ನಮ, ಪೂರ್ಣ ಶ್ಲೋಕನ. एवमेतद्यथात्वान् तातत्त्वमात्मानं परमेश्वर। द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम। एवमेतद्यथात्वानं तातत्त्वमात्मानं परमेश्वर। द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम। एवमेतद्यथा तत्त्वमात्मानं परमेश्वर। द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम। ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಪುಟ, ಇವತ್ತೆಷ್ಟು ಸಾಕು. ಮತ್ತೆ ನಾವು ಮತ್ತೆ ಮುಂದಿನ ಕ್ಲಾಸ್ನಲ್ಲಿ ಕಂಟಿನ್ಯೂ ಮಾಡೋಣಂತೆ. ಹಾಂ, ರಾಮ್ ರಾಮ್ ಪುಟ.